हरि अथ पौराणिकं श्रीसूक्तं देज्यभिषेके पौराणं श्रीसूक्तं हरि ओम। हिरण्यवर्णाङ्गिमरोप्यहारां चन्द्राङ्गदीयां च हिरण्यरूपां लक्ष्मीं मृगीरूपधरां श्रियं त्वं मदर्थमाकारय जातभेद यस्यां सुलक्ष्म्यामहमागतायां हिरण्यगोस्वात्पदमित्रदासां लभेयमासूय न पाहिनीं तां मदर्थमाकारय जातभेद प्रत्याह्वयेतामहमस्वपूर्वां देवीं श्रियं मध्यरथां समीपम् प्रबोधिनीं हस्तिषु बृंहितेना हुता मया सा क्रीडसेवतां मां कां सुस्मितां तामिहद्मवर्णामार्द्रां सुवर्णां वर्णां ज्वलन्तीं तृप्तां हि भक्तानत तर्पयन्तीं मुपक्वैहं कमलासनस्थां लोके ज्वलन्तीं जससा प्रभाषां चन्द्रामुदामुत देवजुष्टां तां पद्मरूपां शरणं प्रपद्ये श्रियं ब्रूणे त्वं व्रजतामलक्ष्मीं वनस्पतिस्ते तपसोधिजातो वृक्षोत बिल्वस्तरुणार्कवर्णीं फलानि तस्य त्वदनुग्रहेण माया अलक्ष्मीश्च नुदन्तु बाह्या उपैतु मां देव सखः कुबेरः सा दक्षकन्या मणिना च कीर्तिः जातोऽस्मि राष्ट्रे किलमर्त्यलोके कीर्तिं समृद्धिं च ददातु मह्यम् शुत्रूंसाङ्गिमलिनामलक्ष्मीं त्वग्रजां तामुतनाशयामि सर्वामभूतिं यसमृद्धिमम्बे गृहां च निष्कासय मे धृतं त्वं केनाप्यधर्षामत गन्धजिह्वां पुष्टाङ्गवाश्वादियुतां च नित्यं पद्मालये सर्वजनेश्वरीं तां प्रत्याह्वयेऽहं खलु मत्समीपम् लभे मयि श्रीमनसश्च कामं वाचस्तु सत्यं च सुकल्पितं वै अन्नस्य भक्षं च पयः पशूनां सम्पत्तिमज्याश्रयतां यशश्च मयि प्रसादं कुरु कर्दमत्वं प्रजावती श्रीरवद्वयाहि कुले प्रतिष्ठापय मे श्रियं वै त्वन्मातरं तामुत पद्ममालाम् स्निग्धानि चापो अभिसृज्वत्वजस्रम् चिक्लीतवासं कुरु मद्गृहे त्वं कुले श्रियं मातरमासु वेद्य श्रीपुत्रः संवासयतां च देवी तां पिङ्गलां पुष्करिणीं च लक्ष्मीं आर्द्रां च पुष्टिं शुभपद्ममालां
चंद्र प्रकाशां च हिरण्यरूपां मदर्थमाकारय जातवेद आर्द्रां तथा दष्टिकरां सुवर्णां तां यष्टिरूपामत हेममालां सूर्य प्रकाशां च हिरण्यरूपां मदर्थमाकारय जातवेद यस्यां प्रभूतं कनकं च गावो दास्यस्तु रंगां पुरुषां स सत्यां विन्देयमासो यनपायिनीं तां मदर्थमाकारय जातवेद श्रियः पञ्चदशः श्लोकं सूक्तं पौराणमन्महं जपते जूयाचाज्यं श्रीयुत सततं भवेत् इति पौराणिकं श्रीसूक्तं सम्पूर्णम्।